देवस्य गृहे मनयो वसन्ति देवानां कवयः पार्थिवासः। देवाजितं मे सुमनस्य मानो दिवि देवा वसवो दीर्घमायुः। अग्निर्वसुचिर्भव आदित्यैव तेजो भव विष्णुर्वश्रीमान् भव ब्रह्मायुरायुर्भव आयुरायुर्भव। धान्यं धनं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः। शतमानं भवति शतायुः पुरुषः शतेन्द्रिय आयुष्येवेन्द्रिये प्रतितिष्ठति। सर्वेषां यजमानानां भक्तजनानाम् आयुरारोग्य ऐश्वर्याभिवृद्धिरस्तु। नूतनसंवत्सरायाम् आङ्ग्लसंवत्सराणां यजमानस्य सर्वेषाणां यजमानानां व्यापारसंस्थायां दिनदिनाभिवृद्धिद्वारा इतोपि महदैश्वर्यप्राप्तिरस्तु। श्री पार्वती परमेश्वर सूर्यचंद्र अनुग्रह प्रसादता सिद्धिद्वारा यजमानस्य संपूर्ण शरीर आरोग्यता सिद्धिरस्तु। नूतन संवत्सरायाम् आङ्ग्ल संवत्सराणां यजमानस्य मनोभीष्टा फलसिद्धिरस्तु।